तां नद्योऽभिसमाहन्ति तां नद्योऽभिसमाहन्ति तां नद्योऽभिसमाहन्ति तां नद्योऽभिसमाहन्ति तां नद्योऽभिसमाहन्ति सोरुस्ततीरनिवर्तते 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 एवं नानासमुत्थानाः एवं नानासमुत्थानाः एवं नानासमुत्थानाः एवं नानासमुत्थानाः एवं नानासमुत्थानाः कालाः संवत्सरग्श्रिताः कालाः संवत्सरग्श्रिताः कालाः संवत्सरग्श्रिताः कालाः संवत्सरग्श्रिताः कालाः संवत्सरग्श्रिताः अणुशिश्च महशिश्च अणुशिश्च महशिश्च अणुशिश्च महशिश्च अणुशिश्च महशिश्च अणुशिश्च महशिश्च सर्वे समभजन्ति तं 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 सतैः सर्वैः समाविष्टः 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 ऊरुस्तन्न निवर्तते ऊरुस्तन्न निवर्तते ऊरुस्तन्न निवर्तते ऊरुस्तन्न निवर्तते ऊरुस्तन्न निवर्तते अधिसंवत्सरं विद्यात् अधिसंवत्सरं विद्यात् अधिसंवत्सरं विद्यात् अधिसंवत्सरं विद्यात् अधिसंवत्सरं विद्यात् तदेव लक्षणे तदेव लक्षणे तदेव लक्षणे तदेव लक्षणे तदेव लक्षणे